శ్రీ పుష్పదంత విరచితం శివమహిమ్న స్తోత్రం. महिम्नः पारन्ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः तथा वाच्यः सर्वस्वमतिपरिमाणावधि गृणन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यत्तत् जगदुदयरक्षाप्रलयकृत् त्रयी वस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीयाम् अरमणीं विहन्तुं व्याक्रोशिं विदधतैकैके जडधियः किमीहः किङ्कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वयि अनवसरदुस्थो हतधियः कुतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगताम् अजन्मानो लोकाः किमवयववन्तोऽपि जगतामधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवर संसेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यात् ऋजुकुटिलनानापथजुषां नृणामेको गम्यः त्वमसि पयसामर्णव इव महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेति यत्तव वरदतन्त्रोपकरणम् सुरास्तान्तामृद्धिं दधति तु भवद्भ्रूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चिद्ब्रूते सकलमपरस्त्वध्रुवमिदं परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्रेमित्वा न खलु ननु दृष्टा मुखरताम् तवैश्वर्यं यत्नाद्यदुपरि विरिञ्चिर्हरिरथः परिच्छेत्तुं यातौ अनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणभ्यां गिरिशयत् स्वयन्तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरिव्यतिकरं दशास्यो यद्बाहून् अभृतरणकण्डूपरवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्तेः त्रिपुरहर विस्फूर्जितमिदम् अमुष्य त्वत्सेवासमधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पाताळेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्रम्नो वरद परमोच्चैरपि सतीम् अधश्चक्रे बाणः परिजनविधेयत्रिभुवनः
न तच्चित्रं तस्मिन् वरिवसितरित्वच्चरणयोः न कस्या उन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्डक्षयचकित देवासुरकृपा विधेयस्यासीद्यस्त्रिणयन विषं संहृतवतः सकल्माषः कण्ठे न तव कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखाः सपश्यन्नीश त्वाम् इतरसुरसाधारणम् अभूत् स्मर्तव्यात्मा न हि वसिषुपथ्यः परिभवः महीपादाघाताद्व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्यद्भुजपरिघ रुग्णग्रहगणं मुहुर्द्यौर्दौस्त्यं यात्यनिभृत जटाताडिततट जगद्रक्षायै त्वं नटसि ननु वामैव विभुता वियद्व्यापी तारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः शिरसि लघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयन्तेन कृतमिति अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथः क्षोणी यन्तास्यतधृतिः अगेन्द्रो धनुः अथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिस्यरयिति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रभुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोर्यदेकोनेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम् क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं हलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा कृतपरिकरः कर्मसु जनः क्रिया दक्षो दक्षः क्रतुपतिः अधीशस्तनुभृतां ऋषीणामर्त्विज्यं शरणदसदस्याः सुरगणाः क्रतुभ्रेशस्त्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुः श्रद्धाविधुरम् अभिचाराय हि मखाः सतां वर्त्म त्यक्त्वा श्रुतिसमधिगम्यं सह भुवं घृणामप्युन्मूल्य स्वजनविषयस्नेहगुणितां द्विजः कृन्तन् पादे पितरमपराद्धं त्वयि विभो मनुष्यत्वं सद्यः त्रिदश परिणामेन विजहो